श्रीगुरुभ्यो नमः। हरि ओं श्रीगणेशाय नमः। श्रीमात्रे नमः। ओं समाकृत्यै नमः। श्रीमद्देवी भागवत महापुराण मूलपारायणं स्कंदं 1 अध्याय। ओं नमः चंडिकायै ऋषयो वोचुः सौम्य व्यासस्य भार्यायां कस्यां जातः सुतः शुकः कथं वा कीदृशो येन पठितेयं सुसंहिता अयो निजस्त्वया प्रोक्तः तथाचारनिजः शुकः सन्देहोऽस्ति महांस्तत्र कथयाद्य महामते गर्भयोगी श्रुतः पूर्वं शुको नाम महातपाः कथं च पठितं तेन पुराणं बहुविस्तरं सूत उवाच पुरा सरस्वती तीरे व्यासः सत्यवती सुतः आश्रमे कलविं कौतु दृष्ट्वा विस्मयमागतः जातमात्रं शिशुं नीडे मुक्तमण्डान् मनोहरं ताम्रास्यं शुभसर्वाङ्गं पिच्छां कुरविवर्जितं तौ तु भक्ष्यार्थमत्यन्तं रतौ श्रमपरायणौ शिशोश्चं चुपुटे भक्ष्यं क्षिपन्तौ च पुनः पुनः अङ्गेनाङ्गानि बालस्य दर्शयन्तौ मुदान्वितौ चुम्पन्तौ च मुखं प्रेम्णा कलविं कौशिशो शुभं वीक्ष्य प्रेमाद्भुतं तत्र बाले चटकयोत्तथा व्याससिन्धुरकामं मनसा समचिन्तयत् तिरश्चामपि यत् प्रेम पुत्रे समभिलक्ष्यते किं अथवा वार्धके प्राप्ते परिचर्यां करिष्यति पुत्र परमधर्मिष्ठः पुण्यार्थं कलविङ्कयोः अर्जयित्वा तवा द्रव्यं पितरो तर्पयिष्यति अथवा प्रेतकार्याणि करिष्यति यथा विधि अथवा किं गया श्राद्धं गत्वा संवितरिष्यति नीलोत्सर्गं च विधिवत् प्रकरिष्यति बालकः संसारेऽत्र समाख्यातं सुखानामुत्तमं सुखं पुत्रगात्र परिष्वं गो नालनं च विशेषतः अपुत्रस्य गतिर्नास्ति स्वर्गो नैव च पुत्रादन्यतरन्नास्ति परलोकस्य साधनम् दृश्यतेऽत्र समक्षं तन्नानुमानेन साध्यते पुत्रवान् मुच्यते पापादाप्तवाक्यं च शाश्वतम् आधुरे मृत्युकालेऽपि भूमिशय्या गतो नरः करोति मनसा चिन्तां दुःखितपुत्रवर्जितः धनं मे विपुलं गेहे पात्राणि विविधानि च मन्दिरं सुन्दरं चैतत् कोऽस्य स्वामी भविष्यति मृत्युकाले मनस्तस्य दुःखेन प्रमते यतः अतोऽस्य दुर्गतिर्नूनं भ्रान्तचित्तस्य सर्वथा एवं बहुविधां चिन्तां कृत्वा सत्यवती सुतः निःश्वस्य बहुधा चोष्णं विमनासां बभूवः विचार्य मनसात्यर्थं मनसा चिन्तयामास कं देवं समुपास्महे वरप्रदाननिपुणं वाञ्छितार्थप्रदं तथा विष्णुं रुद्रं सुरेन्द्रं वा ब्रह्माणं वा दिवाकरं गणेशं कार्तिकेयं च पावकं वरुणं तथा एवं चिन्तयतस्तस्य नारदो मुनिसत्तमाः यदृच्छया समायातो वीणापाणि समाहितः तं दृष्ट्वा परमप्रीतो व्यास सत्यवती सुतः कृत्वा अर्घ्य आसनं दत्वा पप्रच्छ कुशलं मुनिं श्रुत्वा तत्कुशलप्रश्नं पप्रच्छ मुनिसत्तमः चिन्तातुरोऽसि कस्मात् त्वं द्वैपायनवत स्वमे व्यासोवाच पुत्रस्य गतिर्नास्ति न
तपसा तोषयाम्यद्य कं देवं वाञ्छितार्थदम् इति चिन्तातुरोऽस्म्यद्य त्वामहं शरणं गतः सर्वज्ञोऽसि महर्षे त्वं कथयाशु कृपानिधे कं देवं शरणं यामि यो मे पुत्रं प्रदास्यति सूत उवाच इति व्यासेन पृष्टस्तु नारदो वेदविन्मुनिः उवाच परया प्रीत्या कृष्णं प्रति महात्मनाः नारद उवाच पाराशर्यमहाभाग यत्त्वं पृच्छसि मामिह तमेवार्तं पुरा पृष्टः पित्रा मे मधुसूदनः ध्यानस्थं च हरिं दृष्ट्वा पिता मे विस्मयं गतः पर्यपृच्छ कारणं सर्वलोकानां देवदेवं जगद्गुरुं वासुदेवं जगन्नाथं तप्यमानं महत्तपः ब्रह्म उवाच देवदेव जगन्नाथ भूतभव्य भवत्प्रभो तपश्चरसि कस्मात् त्वं किं ध्यायसि जनार्दन विस्मयोऽयं ममात्यर्थं त्वं सर्वजगतां प्रभुः ध्यानयुक्तोऽसि देवेश किं च चित्रमतः परं त्वन्नाभिकमला जातः कर्ताहम् अखिलस्य त्वत्तः कोऽप्यधिकोऽस्त्यत्र तं देवं ब्रूहि मापते जानाम्यहं जगन्नाथ त्वमादि सर्वकारणं कर्ता पालयिता सूर्यो भ्रमति चाकाशे वायुर्वा शुभाशुभः अग्निस्तपति पर्जन्यो वर्षति त्वदाज्ञयां त्वं तु ध्यायसि कं देवं संशयोऽयं महान् मम तत्तः परं न पश्यामि देवं वै भुवनत्रये कृपां कृत्वा वदस्वाद्य भक्तोऽस्मि तव सुव्रत महतां नैव गोप्यं हि प्रायः किञ्चिदिति स्मृतिः तच्छ्रुत्वा वचनं तस्य हरिराह प्रजापतिं शृणुष्वैकमना ब्रह्मास्त्वां ब्रवीमि मनोगतं यद्यपि त्वां शिवं मां च स्थितिसृष्ट्यन्तकारणम् जगत्संजनने शक्तिः त्वयि तिष्ठति राजसी सात्विकी मयि रुद्रे च तामसी परिकीर्तिता तया विरहितस्त्वं न तत्कर्म करणे प्रभुः नाहं पालयितुं शक्तः सहर्तुं नापि शङ्करः तदधीना वयं सर्वे वर्ताम सततं विभो प्रत्यक्षे च परोक्षे च दृष्टान्तं शृणु सुव्रत शेषे स्वपिमि पर्यङ्के परतन्त्रो न संशयः तदधीन सदोत्तिष्ठे काले कालवशं गतः तपश्चरामि सततं तदधीनोऽस्म्यहम् प्रत्यक्षं तव धर्मज्ञ तस्मिन्नेकार्णवे पुरा पञ्चवर्षसहस्राणि बाहुयुद्धं मया कृतं तौ कर्णमलजौ दुष्टौ दानवो बदगर्वितौ देवदेव्या प्रसादेन निहतौ मधुकैटभौ तदा त्वया न किं ज्ञातं ज्ञकारणं तु परात्परं शक्तिरूपं महाभाग किं पृच्छसि पुनः पुनः यदि च पुरुषो भूत्वा विचरामि महार्णवे कच्छपकोलसिंहश्च वामनश्च युगे युगे न कस्यापि प्रियो लोके तिर्यग्योनिषु सम्भवः नाभवं स्वेच्छया
पुरा पुरस्तेजशिरो मदीयं गतं धनुर्ज्यास्खलनात् क्वचापि त्वया तदा वाजिशिरो गृहीत्वा संयोजितं शिल्पिवरेण भूयः हयाननोऽहं परिकीर्तितश्च प्रत्यक्षमेतत्तव लोककर्तः विडम्बनेयं किल लोकमध्ये कथं भवेदात्मपरो यदि स्यात् तस्मान्नाहं स्वतन्त्रोऽस्मि शक्त्यधीनोऽस्मि सर्वथा तामेव शक्तिं सततं ध्यायामि च निरन्तरं नातः परतरं किञ्चिज्जानामि कमलोद्भव नारदोवाच इत्युक्तं तेन चाप्यहमुक्तोऽस्मि तथैव मुनिपुङ्गव तस्मात् त्वमपि कल्याणपुरुषार्थाप्तिहेतवे असंशयं हृदभोजे भज देवी पदाम्बुजं सर्वं दास्यति सा देवी यद्यदिष्टं भवेत्तव सूत उवाच नारदेनैव मुक्तस्तु व्यासः सत्यवती सुतः देवी पादाब्जनिष्णातः तपसे प्रययौ गिरौ इति श्रीमद्देवी भागवते महापुराणाष्टोदश साहस्र्यां संहितायां प्रथमस्कन्धे देवी सर्वोत्तमेति कथनं नाम चतुर्थोऽध्यायः। ओं श्री जगदम्बार्पणमस्तु।